तेन चराचरं दर्शितं येन तस्मै श्रीगुरुवे नमः। गुरु मंत्र से आहुति करेंगे। ओम श्री गुरु स्वाहा। ओम श्री गुरुवे स्वाहा। ओम श्री गुरुवे स्वाहा। ओम श्री गुरुवे स्वाहा। ओम श्री गुरुवे स्वाहा। जल छोड़े। अनेन होमेन कुलदेवताः गुरुदेवाः प्रीयतां नमः। ठाकुर जी को प्रणाम। ओम नमो स्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। आहुति करेंगे। हरि ओम। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। भूमिको सर्वतस्मिन्वान्यतिष्ठदशाङ्गुलम्। नारायणाय स्वाहा। ओम वेदगुं सर्वं जद्भूतं जगवाभ्यम्। भूतामृतस्येषा नो यदन्नेनातिरोहति। नारायणाय स्वाहा। ॐ एतावानस्य महिमान्तो जानान्तपोरुगः। पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि। नारायणाय स्वाहा। ॐ त्रिपादो त्वौदित्पुरुगः पादोऽसिंहा भवतो नः। ततो विभङ् व्यक्रामत्साशनानशनेऽभि। नारायणाय स्वाहा। ॐ ततो विराडयाय विराजो अधिपूरुगः। जातो अत्यरिच यद्वशात् भूमिमतो पुरः। नारायणाय स्वाहा। ॐ तस्माज्ज्ञा सर्वाहुतः संस्कृतं बृहदायम्। पशोस्ताचक्रे वायव्यानारण्या ग्राम्याश्च ये। नारायणाय स्वाहा। ॐ तस्माज्ज्ञा सर्वाहुतारितः सामानि जिमिरे। छन्दागुंसि यन्निरे तस्माद्युयुस्तस्मादजायत। नारायणाय स्वाहा। ॐ तस्मादश्वा अजायं दजेकेजो मयादतः। आवोहयन्निरे तस्मात् तस्मात् ख्यातावयामयः। नारायणाय स्वाहा। ॐ तं यज्ञं परिः परोक्षं पुरुषं जातमग्रतः। तेन देवाय साध्यारिभयस्य ये। नारायणाय स्वाहा। ॐ पुरुषं यदनोः कथिता व्यकथयन्। मुखं किमस्यासीर्किं बाहो किमोरो पादाउच्येते। नारायणाय स्वाहा। ॐ ब्रह्मणोऽस्य मुखमासीत् बाहोरायण्यः कृतः। ऊरोदस्य जपैष्यः पव्यागो शूद्रो अजायत। नारायणाय स्वाहा। ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नारायणाय स्वाहा। ॐ नाभ्यायासीदन्तरिक्षगुं शीर्ष्णाद्योः समावर्तत। भूमिर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्। नारायणाय स्वाहा। ॐ पुरुषे।